मंगलाचरणम्। ओम सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्ति शान्ति शान्तिः। पवित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते कौमुदीयं विरच्यते। कारक प्रकरणे अधिकरण विषये सप्तमी विभक्तेः कुत्र कुत्र उपयोगः कीदृशः उपयोगः भवति तद्विषये अस्माभिः किञ्चित् पठितं। सूत्राणाम् आवर्तनं कृत्वा अहम् अद्यतनं विषयं प्रति आगच्छामि। आयुक्तकुशलाभ्यां च असेवायाम् इति उक्तम्। आसेवायां क्षम्यताम्। यत्र यत्र आयुक्त कुशलः इति शब्दप्रयोगः भवति तादृशः अर्थः यत्र भवति तत्र सप्तमी अपि कर्तुं शक्या षष्ठी अपि कर्तुं शक्या इति उक्तम्। उदाहरणं किम्? आयुक्तः ही इज एंगेज्ड इन हरिपूजा और ही इज अ कुशल इन हरिपूजा और ही इज अ कुशल प्रवीण एक्सपर्ट इन हरिपूजा। दैट वे वी कैन से हरिपूजनस्य कुशलः अयम्। ये व्यक्ति हरिपूजा का कुशल अर्थ करते समय जब हम ट्रांसलेट करते हैं तो सप्तमी लेते हैं। ओके, ही स्किलफुल ऑफ जी। ओके, अग्रिमं सूत्रम् आसीत् पठितम् आसीत्। यतश्च निर्धारणं यत्र निर्धारणं क्रियते नाम whenever we want to compare that time we need to use either षष्ठी or सप्तमी। for example नृणां ब्राह्मणः श्रेष्ठः, मनुष्येषु ब्राह्मणः श्रेष्ठः अथवा मनुष्याणां ब्राह्मणः श्रेष्ठः। नृ इत्यस्य मनुष्य इति अर्थः। तो ब्राह्मणों किम मनुष्येषु मनुष्यों में ब्राह्मण श्रेष्ठ है। अर्थ करते समय सप्तमी का करेंगे। यद्यपि नृणाम ऐसा दिया है, ब्राह्मणों किम मनुष्यों का ब्राह्मण श्रेष्ठ ऐसा हिंदी में तो नहीं होगा, है ना। इंग्लिश में कैसे करेंगे? नृणाम इति षष्ठी दृश्यते, नृषु इति सप्तमी। यदि अर्थः कर्तव्यः अस्य वाक्यस्य कीदृशः अर्थः कर्तव्यः? Brahmana is श्रेष्ठ among men, that would be the meaning. Among men, ये among जो प्रिपोजिशन यूज होता है ये षष्ठी के साथ होता है या सप्तमी के? षष्ठी के साथ, राइट? नहीं, सप्तमी के ना, षष्ठी के साथ तो ऑफ होगा। ओके, तो षष्ठी के लिए कैसे यूज करेंगे मैं वो देखना चाहता था। यदि ट्रांसलेशन करते इसी सेंटेंस का नृणाम ब्राह्मणः श्रेष्ठ, इंग्लिश में कुछ होता है वैसा कुछ प्रीपोजिशन अलग सा कुछ? India's best bowler, for example, या India's best batsman, तो wouldn't it be भारतस्य श्रेष्ठः? But it won't be appropriate here. नृणाम अच्छा, ब्राह्मणः श्रेष्ठः. Okay, let's use सप्तमी only. Among men, Brahmana is great, superior actually. Okay. So निर्धारणं कृतं तत्र जाति विषये किंचित् चिन्तनं कृत्वा पृथक्करणं कृतं। नृणां मनुष्यजाति मध्ये अपि ब्राह्मणजातिः श्रेष्ठा इति अर्थः। गवां गोषु वा कृष्णा बहुक्षीरा, गुणः कः? बहु क्षीरं ददाति इति कृत्वा बहुक्षीरा। का कृष्णा, कृष्णा नाम कपिला, कपिला या भवति, ब्लैक काउ या भवति, she gives more milk, that is the meaning. So this is a guna of that kapila gotvam. मनुष्याणां मनुष्येषु वा क्षत्रिय शूरतमः। अगेन अत्र पृथक्करणं कृतं, निर्धारणं यस्मात् कृतं तत्र षष्ठी च सप्तमी च भवति इति अर्थः। अग्रे पंचमी विभक्तेः अधुना पुनः विभागः क्रियते। विभक्तः डिफरेंट
is shown, difference is shown. माथुराः पाटलिपुत्रकेषु आढ्यतराः, आढ्यतराः धनिकाः इति अर्थः. केभ्यः के धनिकाः? के धनिकाः? माथुराः धनिकाः. Those people who live in Mathura, they are rich people. Comparing with Pataliputram, not Pataliputram, yeah, Pataliputra kebhyah, those people who live in Pataliputra. So that is how. Athva Mathura Pataliputrat Sukumaratara. Sukumaratara means beautiful. It is more beautiful than Pataliputra. And Mathura, people who live in Mathura are more rich than Pataliputra, right? More rich is appropriate use or not? Richer. Richer. Okay. साधु निपुणाभ्याम अर्चायाम सप्तम्य प्रत्यये. साधु शब्दः अथवा निपुणः शब्दः अस्य उपयोगः यदा करणीयं भवति तदा सप्तमी कर्तव्या. किन्तु कस्मिन् अर्थे? अर्चायाम अर्थे, टू शो रिस्पेक्ट. बट along with sadhu shabda, nipuna shabda, there should not be use of prati shabda. So that was the example. Matari sadhu, saha matari sadhuhu asti, saha matari nipunaha asti. That is the meaning. He is a good for mother, or he is good fellow for, he is nipunaha for mother. That way we can take. Prati shabdasya yoge सप्तमी न भवति इति तस्य अर्थः. उदाहरणं किं प्रदीयते? साधुः देवदत्तः मातरं प्रति, अतः मातरि इति न क्रियते, यद्यपि साधु शब्दस्य प्रयोगः अस्ति. इवन दो वी आर यूजिंग साधु शब्द, we should not do saptami. Why? Because there is a use of prati shabda. Whenever we use prati shabda, we cannot do saptami. That is the rule. Then archayam kim? Archayam ityasmin अर्थे एव तत्र साधु निपुणाभ्याम शब्दाभ्याम योगे सप्तमी कर्तव्या. Kintu to show respect, if there is no, in the sense, if we are not focusing on respect part, then we cannot do even saptami. Udharanam pradiyate nipunah radnyah vrityah. Radnyah iti षष्ठी विभक्ति अस्ति. तत्र यद्यपि निपुण शब्दस्य प्रयोगः अस्ति, even though we are using निपुणः शब्द, but it is not in respect अर्थ. That's how अर्चायाम अर्थे नास्ति इति कृत्वा. It is just showing a sambandha. Vrityah is nipuna. Of whom? Of Radnyah. So Shashti Vibhakti is used to show sambandha. So seventh case we cannot use because archayam arthe ayam nipunah shabdah nasti. Iha nama asmin vakye tattva kathane tatparyam. It is just a fact. That's how seventh case cannot be used. Rajani athva Radni shabda cannot be used. Okay. Then Vartikara says, you just explained that saptami apratehe. Apratehe nama prati shabda yoge tatra saptami na bhavishyati. Yada vayam prati shabdasya upayogam vakya kurmah. Tatra saptami na kartavya. Tatra kevala dvitiya bhavishyati. वार्तिककारः इतोपि किमपि ऐड करोति. वार्तिककारस्य सह जॉब भवति, तस्य कार्यं भवति. किं यद् यद् अवशिष्टं, यद् अन्यथा उक्तं, यत् अधिकम् उक्तं, तत्र किञ्चित् योजयामः इति. अत्र तु अनुक्तम् आसीत् परिशब्द अथवा अनुशब्द अनुक्तः आसीत् पाणिनिना. वार्तिककारः वदति इदमपि योजयतु इति. प्रतिशब्दस्य योगे द्वितीया भवति, तथैव परिशब्दस्य योगे द्वितीया भवति, अनुशब्दस्य योगे द्वितीया भवति. यदा यदा प्रतिशब्दं वाक्यं प्रतिशब्दः परिशब्दः अनुशब्दः वाक्ये अस्ति तदा सप्तमी कर्तुं न शक्या इति अभिप्रायः. वार्तिकं यदा अस्ति सूत्रे तदा तद्वार्तिकं सूत्रेण सह पठन्तु. कथं भविष्यति अर्थ? साधु निपुणाभ्याम अर्चायाम सप्तमी अप्रति अपरि अनु आनु इति कर्तुं शक्यं विभन्नं यदि पदं क्रियते चेत्. अप्रतेः अपरेः आन्वोः इति कर्तुं शक्यं. अथवा समस्तपदमपि कर्तुं शक्यम्. अस्तु, अग्रे सरामि.
प्रसीत उत्सुकाभ्यां तृतीया च। इदं सूत्रं वस्तुतः रघुवंशे मया एतद् वक्तव्यम् आसीत्, यतोहि यस्तने कक्षायाम् अस्माभिः आत्मपुत्रसमुत्सुकः आत्मजन्मसमुत्सुकः क्षम्यताम् अयं शब्दः दृष्टः। यदा मया विग्रहः समस्तपदस्य विग्रहः यदा कृतः तदा तृतीया विभक्ता प्रयुक्ता, तृतीया च सप्तमी च भवति। वस्तुतः तैः मल्लिनाथेन सप्तमी विभक्ति तत्र प्रतिपादिता। तृतीया अपि कर्तुं शक्यम् इति अनेन सूत्रेण ज्ञायते। अभ्यां योगे नाम प्रसीत शब्दः यदि अस्ति, उत्सुक शब्दः यदि अस्ति, तस्य योगे सप्तमी तु भवति, तृतीया अपि भवति इति अर्थः। आत्मजन्मनि उत्सुकः इति कर्तुं शक्यते, अथवा आत्मजन्मेन उत्सुकः आत्मजन्मनि उत्सुकः इति सप्तमी। वन हू इज डिजायर ऑफ गेटिंग सन, आत्मजन्म इति प्रथमं तत्र बहुव्रीहि कुर्मः। आत्मनः जन्म यस्य, आत्मा से जिसका जन्म होता है, खुद से जिसका जन्म होता है वो होता है पुत्र। सो पुत्रे यह उत्सुकः अस्ति, पुत्रस्य जन्मनि यह उत्सुकः अस्ति, सः पुत्रजन्म समुत्सुकः अथवा आत्मजन्म समुत्सुकः इति कर्तुं शक्यम्। सप्तमी कर्तुं शक्य अथवा तृतीया अपि। अस्तु, उदाहरणं किं प्रदीयते? उच्यते प्रसीतः हरिणा अथवा प्रसीतः हरौ इति एकं वाक्यं कर्तुं शक्यते, अथवा उत्सुकः हरिणा अथवा उत्सुकः हरौ। Both way we can make. Greatly desirous of Lord Hari. So while translating now, again preposition is used as of, but we need to understand he is a greatly desire in Hari. Saptami, by Hari. Would we is it going to be appropriate if we use by? Greatly desire? No, na? greatly desired by greatly desired by devotee, पर devotee इसमें है नहीं, इसलिए हरिणा इति तृतीया क्रियते, किन्तु अर्थकरणवेलायाम् एवमेव कुर्मः वयम्। अस्तु, निद्रायाम् अथवा निद्रया वा उत्सुकः, तो सप्तमी अपि प्रदर्शिता, निद्रायाम् उत्सुकः, निद्रया उत्सुकः, बोथ वे वी कैन, लॉन्गिंग फॉर स्लीप। केशैः प्रसीतः अथवा केशेषु प्रसीतः, बहुवचनं कृतं। क्षम्यताम्, in negative meaning still we can use the saptami. Saptami. Like Kans was very excited to Krishna's birth, right? Who was excited? Kans was Maharaja Kans was very excited when they give the birth to a child. So at that time, when we make the sentence, it will become very negative way, right? Yeah, sentence would be like Krishna janme samutsukah, Krishna janme utsukah, अथवा कृष्ण जन्मेन उत्सुकः। जन्म शब्द नपुंसकलिंगम खलु, कृष्ण जन्म में जो उत्सुक है, ऐसा करके कृष्ण जन्मेन तृतीया अपि कर्तुं शक्या, कृष्ण जन्मे इति सप्तमी अपि कर्तुं शक्य। कृष्णस्य जन्मे उत्सुकः, कृष्णस्य जन्मेन उत्सुकः इति कर्तुं शक्यम्। अस्तु, अग्रे। नक्षत्रे च लुपि इति सूत्रमपि अधीतं। तस्य अर्थः, यदि नक्षत्रवाचकः शब्दः अस्ति, तत्र यः प्रत्ययः कृदन्त प्रत्यय, तद्धित् प्रत्यय यत् क्रियते खलु, तद्धित् प्रत्ययः, तस्य यदि लोपः कृतः वर्तते, तदा तृतीया च सप्तमी च कर्तुं शक्या। उदाहरणं प्रदीयते, मूलेन आवहेत् देवीं and श्रवणेन विसर्जयेत्। We should do avahanam of Devi
in Moola Nakshatra, on Moola Nakshatra, and Shravanena Visarjayet. We shall do Visarjanam of Devi on Shravana Nakshatra, right? On Shravana Nakshatra. That is the meaning. So Moolena Tritiyapi Shakya अथवा सप्तमी मूले आवहेत देवीम, मूल नक्षत्रे देवीम आवहेत इति अर्थः। तथैव श्रवणे इति सप्तमी, श्रवणे देवीम विसर्जयेत, श्रवण नक्षत्रे देवीम विसर्जयेत इति अर्थः। अस्तु इति। How can we say Rohinya Krishna Avtaram? अवातरत् इति कर्तुं शक्यं। तत्र सप्तमी तु भवति, यतोहि तत्र प्रत्यय लुक् नास्ति। सप्तमी कर्तुं शक्या। रोहिण्यां कस्य जन्म? कृष्णस्य। रोहिण्यां कृष्णस्य जन्म अभूत् अथवा कृष्णः अवातरत्। रोहिणी नक्षत्रे कृष्णः अवातरत्, अवतीर्ण हुए, अवतीर्णः इति कर्तुं शक्यम्। अवातरत् इति लङ्लकारान्तरूपं। लुप् किं, क्षम्यतां, लुपि किं? सूत्रे लुप् इति शब्दः किमर्थं स्थापितम् अथवा लुपि इति शब्दः कस्मात् स्थापितः? यदि सः शब्दः न उच्यते चेत्, उच्यते न, तथा न, यत्र यत्र नक्षत्रवाची शब्द अस्ति पुनः तत्र यः योजितः प्रत्ययः अस्ति तस्य लोपः आवश्यकः, तदा एव तृतीया भवति, सप्तमी च भवति। अन्यथा न। यत्र प्रत्ययस्य लोपः नास्ति तत्र केवला सप्तमी न तृतीया इति अर्थः। तदेव उदाहरणं प्रदीयते। पुष्य इति शब्दविशेषः, तत्र प्रत्ययस्य लोपः नास्ति इति कृत्वा केवलं सप्तमी। पुष्ये शनिः अस्ति, पुष्य नक्षत्रे शनिः अस्ति, तत्र तृतीया न कर्तुं शक्या। पुष्येन शनि अस्ति इति न कर्तुं शक्यम्। सः अभिप्रायः ज्ञातव्यः। अस्तु अग्रे। पुष्य नक्षत्रे तत्र अण् प्रत्ययस्य लोपः नास्ति इति कृत्वा तृतीया न कर्तुं शक्या। अग्रिमम् अस्ति वा अधुना? सप्तमी पंचम्यौ कारकमध्ये नूतनं सूत्रं द्रष्टव्यं पुनः। सप्तमी पंचम्यौ। Avinash ji, I have a question for the previous sutra. But it does not say here whether we should use Tritiya or Saptami in the sutra. It just say Nakshatrena Lupi. Now what happens, if you say Ashtadhyayi Krama, we have to see previous what topic was going on, because each time if we put here Tritiya Saptami, this is the sutrartha. Here you will see Tritiya cha Saptami cha Tritiya Saptamyau stah. Tritiya bhavati Saptami cha bhavati. Sutrartha bhavati. Kintu if we put Tritiya Saptami always in sutra, it is not going to be sutra. Sutra means alpaksharam. Okay. That should be alpaksharatvam, right? That's how Panini did it. Okay. Anuvrat. Thank you. Tritiya Saptamyau iti padam agachat. Okay. अत्र पश्यामः। सप्तमी पंचम्यौ कारकमध्ये। कारकमध्ये नाम अत्र शक्तिद्वयमध्ये इति सूत्रार्थः उक्तः। शक्तिद्वयमध्ये नाम कारकमध्ये कर्ताकारकं कर्मकारकं यदा प्रयुज्यते तस्ते कर्तृकारके यदि मध्ये कालः दर्शितः वर्तते अथवा अध्वन नाम मार्गः दर्शितः अस्ति चेत् तत्र अपि सप्तमी भवति, पंचमी च भवति। उदाहरणेन स्पष्टताम् आगच्छति। अद्य अयम् इति कर्ता, एषः पुरुषः, एषः बालकः, वाट् एवर्, एषः योगी इति अपि कर्तुं शक्यते। अद्य अयं द्वेः भुक्त्वा द्व्याद् वा भोक्ता। अत्र भोक्ता शब्द तृच् प्रत्ययान्त नास्ति, तत्र
एकः लकारः विशेषः वर्तते, तस्य रूपाणि एव एवमेव प्रचलन्ति। भोक्ता इत्यस्य सः भोजनं करिष्यति, फ्यूचर टेन्स, तस्मिन् अर्थे प्रयुज्यते। अद्य भुक्त्वा अयं द्वेः अथवा द्वेहाद्वा भोक्ता means what? Today he will eat, today he have his meal, then he is going to have meal after 2 days. That is the meaning of sentence. Now ayam iti kartrupadam, and in between meal and him a kala is shown. Kartrushakyor madhye ayam kalah, kala is shown, today and day after tomorrow, after 2 days. Today and day after tomorrow, or after 2 days, after 2 days. Okay. So there is a kala shown between this bhojana action of that person. That's how we need to use either saptami or we can use panchami also. Here you can see saptami, dvehe iti saptami, dvyahat iti panchami. So either we can say adya bhuktva ayam purushah dvehe bhokta द्वेहे भोजनं करिष्यति इति सिंपल कुर्वन्तु। अस्य अर्थः एवं कुर्वन्तु, भोक्ता इत्यस्य भोजनं करिष्यति इति लिखन्तु। अथवा अद्य भुक्त्वा अयं द्व्यहात् भोजनं करिष्यति। ओके, सो कर्तृशक्त्योर् मध्ये कर्तृकारके किं दर्शितं? कालः दर्शितः इति। In the similar way, another example to show adhvanam, to show distance. Adhvanam means distance. Ihastho अथवा ihastah ayam, ihastah एषः पुरुषः क्रोशे लक्ष्यं विद्धेत. Standing here, he shall hit the laksham, the what? Mark. Whatever is lakshya, he should hit. So this is the statement. Now here कर्तृ कर्म शक्त्योर मध्ये देशः तत्र विहितः वर्तते इति कृत्वा तस्मिन् देशवाचक शब्दे अध्ववाचक शब्दे सप्तमी च पंचमी च दर्श्यते। कालवाचक शब्दे अस्माभिः सप्तमी कृता तथा पंचमी च कृता। तद्वत् अत्र अध्ववाचक अथवा डिस्टेंस वाचक शब्द योगे सप्तमी पंचमी च भवति इति अर्थः। So basically, Avinash, it means that when we use after or before, we should use 5th or 7th, right? In English, when we say after or before, like 2 days or after a week or before a week, then in Sanskrit we would always be using 5th or 7th vibhakti, है ना? Yes, वैसे ही, लेकिन इसमें विशेषता ऐसी है कि उनके बीच में होना चाहिए कुछ दिखाया हुआ। जैसे कि बीच में काल दिखाया, बीच में उन्होंने डिस्टेंस दिखाया, तो आपको दो वैसे चीजें दिखानी है जिसके बीच में आप काल दिखा सकते हो। मैंने आज खाया और परसों के दिन में खाऊंगा, तो परसों का आज का उनके बीच में उन्होंने काल दिखाया। वैसे ही यहाँ से वहां तक लक्ष्य उस तरफ है, एक कोस पे है और मैं यहाँ खड़ा हूँ। यहाँ खड़ा होते हुए मैंने उस लक्ष्य को भेदना है, तो उनके बीच में उन्होंने एक कोश दिखाया, क्रोश दिखाया, मतलब डिस्टेंस दिखाया। Distance and time. Yeah, distance and time. Okay, thank you. Okay. Again, this was clear by Sutra, but again he continues by saying adhika shabdena yoge shabda yoge saptami panchamyau ishyate. So he says, whenever you are showing distance and time, we can use saptami and panchami, that is sure. But also we have seen some prayogas along with adhika shabda. So whenever adhika shabda comes, along with that we can even use saptami and panchami. That is the meaning. Adhika shabdena saptami panchamyau ishyate. That is the meaning. What is the pramana for that? Where do you see this kind of prayoga? Uchyate tadasmin
तदस्मिन्नधिकम् इति पाणिनिना निर्मितम् एकं सूत्रम् अस्ति। अत्र सूत्रं मया स्थापितं। तदस्मिन्नधिकम् इति दशान्ताड्डः डः प्रत्ययः क्रियते। सूत्रमस्ति, सूत्रार्थः अत्र न ज्ञातव्यः। एकं सूत्रमस्ति, तत्र सप्तम्याः प्रयोगः दृश्यते। तस्मिन् इति सप्तमी केन शब्देन सह? अधिक शब्देन सह। तो अधिक शब्द का यूज हुआ है, उसके साथ सप्तमी यूज की गई है ना, पाणिनि ने ऐसा किया है ना। तो हम भी केवल कालवाचक या मार्गवाचक शब्द के साथ ही नहीं, अधिक शब्द के साथ भी हम सप्तमी कर सकते हैं, पंचमी कर सकते हैं। पंचमी का क्या आपको क्या सोर्स क्या मिला? तो बोलते पाणिनि जी का दूसरा सूत्र मिलता है, यस्मादधिकम यस्य चेश्वर वचनम तत्र पंचमी, ऐसा वाला उन्होंने सूत्र बताया। ठीक है, उसमें भी अधिक शब्द के साथ पंचमी यूज हुई है। तो इन दोनों सूत्र के आधार पे हमें समझता है कि अधिक शब्द के साथ पंचमी भी यूज हो सकती है, सप्तमी भी यूज हो सकती है। दैट इज द तात्पर्य ऑफ दिस कमेंट। एतयोः नाम कालवाचक तथा दिष्टन्तवाचक शब्देन सह पंचमी सप्तमी च दृश्यते, किन्तु अधिक शब्दस्य यदि प्रयोगः भवति तदापि सप्तमी पंचमी च कर्तुं शक्या इति अर्थः। उदाहरणं किम् अस्य कृते? उच्यते लोके अधिकः हरिः। अत्र पश्यन्तु, लोके अधिकः हरि इति सप्तमी कर्तुं शक्या, अथवा लोकाद्वा हरि। मतलब क्या? हरि, लॉर्ड हरि विष्णु इज ग्रेटर देन लोक, इह लोक वा भवेत, अथवा लोकः जनः वा भवेत। लोगों से हरि बढ़कर है। पंचमी भी कर सकते हैं, सप्तमी भी कर सकते हैं। ठीक है, अग्रिमं सरलम अस्ति वस्तुतः। इदं तु जस्ट कर्म प्रवचनीय सप्तम्या विभक्ते है कर्म प्रवचनीय सूत्राणि आरभ्यन्ते। अधिरीश्वरे इति सूत्रम्। अधि इत्यस्य अर्थः भवति ईश्वरः। अधि शब्दस्य प्रयोगः यदा क्रियते, इदं कर्म प्रवचनीयम्। अत्र उपसर्गः कर्म प्रवचनीयं, किञ्चित् तत्र भेदः भवति। उपसर्गे अपि अधिशब्दः आगच्छति। अत्र कर्म प्रवचनीय अधिशब्दः, तस्य अर्थः किम् इति चेत् ईश्वरः, मास्टर ऑफ, ओके, और लॉर्ड, तस्मिन् अर्थे अधिशब्दः प्रयुज्यते। स्वस्वामी भाव संबंधे अधि कर्म प्रवचनीय संज्ञः स्यात्। अधि ऐसा उपसर्ग है ना, उसकी कर्म प्रवचनीय, उनको नया नाम दिया जाएगा कर्म प्रवचनीय। कब? जब स्वस्वामी भाव संबंध दिखाना है। जब वह संबंध दिखाते हैं तो वहां अधिशब्द के साथ ये संज्ञा आ जाती है, उसकी कर्म प्रवचनीय संज्ञा हो जाती है। उसके उदाहरण एक्चुअली आगे वाले सूत्र में आएंगे, लेकिन मैंने यहाँ पहले से आपको थोड़ा आइडिया आ जाने के लिए यहाँ उदाहरण रखा। अधि ब्रह्मदत्ते पांचालाः भवेद्वा, सूत्रे किमस्ति? सूत्रे तु नास्ति। पंचालाः इति स्थापितं, पांचालाः कदाचित् स्यात्, मया द्रष्टव्यं पुनः एकवारम्। अस्तु, व्हाट इज द मीनिंग ऑफ दिस सेंटेंस? पंचालाः, पंचालास आर पंचाला रूल्स ओवर Brahmadatta. That is one sentence. Or if we do Vaiparityam, then Panchaleshu Brahmadatta. Brahmadatta rules over Panchala. That way we can take. Yeah, Panchala. It should be Panchala. That's how Panchali Shabda comes, right? Panchala Deshastha. Correct. Taddit. So, Brahmadatta, his master, he is a lord of Panchala. That's why that is how we are going to take. So Adhi Brahmadattah Adhi Panchaleshu iti vakyam bhavishyati. अथवा पंचालाः ब्रह्मदत्ते अधि, अस्य अर्थः कीदृशः भवति? अग्रिमे सूत्रे स्पष्टतां तत्र भविष्यति। पश्यन्तु, यस्मादधिकं यस्य च ईश्वरवचनं तत्र सप्तमी उच्यते। Whenever अधिकम अधिकत्व दिखाया है, अधिकत्व दिखाया है और ईश्वरत्व दिखाया है, तब सप्तमी विभक्ति हमें यूज करनी है अधि शब्द के साथ।
अथवा उपशब्द के साथ। तो अत्र कर्म प्रवचनीय युक्ते सप्तमी स्यात्, जब जब हम कर्म प्रवचनीय जिसकी जिसकी संज्ञा है, जैसे कि अधि की हमने कर्म प्रवचनीय संज्ञा की, तो उस शब्द के साथ सप्तमी विभक्ति यूज होगी। उदाहरण क्या है, ये तो अधिकत्व दिखाने वाला उदाहरण है। ये उपसर्गवद यहाँ दिख रहा है, लेकिन इसकी भी कर्म प्रवचनीय संज्ञा होती है। उसके लिए हमने द्वितीय वाला और पंचमी वाला कर्म प्रवचनीय संज्ञक जो भी सूत्र है वो हमने छोड़े थे, फिर से हम वो कंटिन्यू करेंगे, वहां मैं ये वाला टॉपिक कवर कर लूंगा, ठीक है। लेकिन यहाँ अर्थ क्या होता है, अर्थ ऐसा है, उपपरार्धे हरेर गुणाः, हरीज क्वालिटीज आर मोर देन परार्ध। परार्ध इज काइंड ऑफ संख्या, नंबर, 1000, सहस्त्रम, लक्षम, वैसे परार्धम ऐसा करके एक संख्यावाचक शब्द है अयम। तो हरि की क्वालिटीज इतने हैं कि वो गिन नहीं सकते, बहुत ज्यादा है, अधिका तस्मिनार्थे। अत्र ऐश्वर्ये तु स्वस्वामीभ्याम पर्यायेण सप्तमी, उसके लिए उदाहरण देते हैं कि जब जब आप अधि, हमने जो पिछला वाला अधीरीश्वरे ऐसा जो सूत्र पढ़ा, वहां अधि शब्द की क्या संज्ञा की, कर्म प्रवचनीय संज्ञा की। उस शब्द के साथ आप पर्याय से सप्तमी विभक्ति कर सकते। पर्याय से कर सकते मतलब भुवि, इसमें भी सप्तमी कर सकते हैं, अथवा राम शब्द इसमें भी सप्तमी कर सकते हैं। कैसे, उच्यते अधि भुवि रामः, लॉर्ड राम इज मास्टर ऑफ अर्थ, right? So bhuvi ramah adhi, that how sentence goes. And another prayoga would be adhi rame saptami krita bhuhu, the earth is under control of Rama, meaning is same but little bit structure changes according to paryaya vachak. Paryaya means either we can use rame saptami or either we can use bhuvi saptami। सप्तमी शौण्डैः, तो समस्त पदम यदि भवति तदा तु सप्तमी न कर्तव्या इति अर्थः। उदाहरणं किम्, उच्यते रामाधीना इति। अन्तिमं सूत्रम् अस्य पश्यामः, विभाषा क्रुयि। अत्र विकल्पेन सप्तमी भवति इति अर्थः। कदा, अधि इत्यस्य प्रयोगः अस्ति किन्तु करोति धातुः यदि वाक्ये अस्ति चेत् तत्र विकल्पेन सप्तमी भवति इति अर्थः। उदाहरणं किं, यदत्र माम् अधिकरिष्यति, माम् अत्र तु द्वितीया विभक्ति, अधिकरिष्यति अस्य अर्थः कः, विनियोक्ष्यते, नाम मुझे किसी कार्य में नियुक्त करेगा। तो हियर अधि शब्द इज यूज्ड along with कृ करोति धातु, that's how we cannot use here saptami is not shown, द्वितीया is shown, अत्र माम अधिकरिष्यति इति। ओके,